सङ्कटहरगणपतिस्तोत्रं प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकं भक्तावासां स्मरेन् नित्यम् आयुःकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं च दुर्दकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विज्ञरम् राजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशन्तु गजाननं द्वादशैतानि नामानि त्रिसंयम्यप्पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद्गणपतिस्तोत्रं षड्भिन्मासैः फलं लभेत् संवत्सरे न सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वायं समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः